सौम्यानागुं सोमपीथिनां निर्भक्तो ब्राह्मणः नेहा ब्राह्मणस्यास्ति समङ्क्तां बर्हिर्हविषा घृतेन समादित्यैर्वसुभिः सम्मरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरङ्क्तां दिव्यन्नभो गच्छतु यत्स्वाहा इन्द्राणी वा विधवा भूयासम् अदितिरिवसुपुत्रा अस्थूरित्वा गार्हपत्या उपनिषदे सुप्रजास्त्वाया संपत्नीपत्या सुकृतेन गच्छताम् यज्ञस्य युक्तौ धुर्यावभूतां सञ्जानानौ विजहतामरातीः दिविज्योतिरजरमारभेतां दशते तनुवो यज्ञियाः ताः प्रीणातु यजमानो घृतेन नारिष्ठयोः प्रशिशमीडमानः देवानां दैव्येऽपि यजमानो मृतोऽभूत् यम्बान् देवा अकल्पयन् ऊर्जो भागगुंशतक्रतु एतद्वान्तेन प्रीणानि तेन तृप्यतमगुं हहौ अहं देवानागुं सुकृतामस्मि लोके ममेदमिष्टन्न मिथुर्भवाति अहं नारिष्ठावनुयजामि विद्वान् यदाभ्यामिन्द्रो अदधात् भागधेयम् अदारसृद्भवतदेव सोमा अस्मिन् यज्ञे मरुतो मृडदानः मानो विददभिभामो अशस्तिः मानो विदद्व्रजनाद्वेष्याया ऋषभं वाजिनं वयं पूर्णमासं यजामहे स नो दोहतागुं सुवीर्यं रागस्पोषगं सहस्रिणं प्राणाय सुराधसे पूर्णमासाय स्वाहा अमावास्या सुभगा सुषेवा धेनुरिव भूय आप्यायमाना सा नो दोहतागुं सुवीर्यं रागस्पोषगं सहस्रिणम् अपानाय सुराधसे अमावास्यायै स्वाहा अभिस्तृणीहि परिधेहि वेदिं जामिं माहि गुंसीरमुयाशयाना होदृषदना हरिताः सुवर्णाः निष्का इमे यजमानस्य ब्रध्ने परिस्तृणीत परिधत्ताग्निं परिहितोऽग्निर्यजमानं भुनक्तु अपागुं रस ओषधीनागुं सुवर्णः निष्का इमे यजमानस्य सन्तु कामदुघाः अमुत्रामुष्मिन् लोके भूपते भुवनपते महतो भूतस्य पते ब्रह्माणं त्वा वृणीमहे अहं भूपतिरहं भुवनपतिः अहं महतो भूतस्य पतिः देवेन सवित्रा प्रसूत आर्त्विज्यं करिष्यामि देवसवितरे तन्त्वा वृणते बृहस्पतिं दैव्यं ब्रह्माणं तदहं मनसे प्रब्रवीमि मनो गायत्र्यै गायत्री त्रिष्टुभे त्रिष्टुब्जगत्यै जगत्यनुष्टुभे अनुष्टुप्पङ्क्त्यै पङ्क्तिः प्रजापतये प्रजापतिर्विश्वेभ्यो देवेभ्यः विश्वे देवा बृहस्पतये बृहस्पतिर्ब्रह्मणे ब्रह्मभूर्भुवः सुवः बृहस्पतिर्देवानां ब्रह्मा अहं मनुष्याणां बृहस्पते यज्ञं गोपाय इदं तस्मै हर्म्यं करोमि यो वो देवाश्चरति ब्रह्मचर्यं मेधावी दिक्षु मनसा तपस्वी अन्तर्दूतश्चरति मानुषीषु चतुष्शिखण्डा युवतिः सुपेशाः हृदप्रतीका भुवनस्य मध्ये मर्मृज्यमाना महते सौभगाय मह्यं धुक्ष्व यजमानाय कामान्
भूमिर्भूत्वा महिमानं बुबोष ततो देवी वर्धयते पयागुंसि यज्ञिया यज्ञं विचयन्ति शञ्च ओषधीराप इह शक्वरीश्च यो मा हृदा मनसा यश्च वाचा यो ब्रह्मणा कर्मणा द्वेष्टि देवाः यश्रुतेन हृदयेनेष्णता च तस्येन्द्रवज्रेण शिरश्छिनद्मि ऊर्णामृतु प्रथमानग्स्योनं देवेभ्यो जुष्टगुं सदनाय बर्हिः सुवर्गे लोके यजमानगुं हि धेहि मान्नागस्य पृष्ठे परमे व्योमन् चतुष्शिखण्डायुवतिः सुपेशाः धृतप्रतीका वयुना निवस्ते सास्तीर्यमाणा महते सौभगाय सा मे धुक्ष्वयजमानाय कामान् शिवा च मे शग्मा चैधि स्योना च मे सुषदा चैधि ऊर्जस्वती च मे पयस्वती चैधि इषमूर्जं मे पिन्वस्व ब्रह्मतेजो मे पिन्वस्व क्षत्रमोजो मे पिन्वस्व विषं पुष्टिं मे पिन्वस्व आयुरन्नाद्यं मे पिन्वस्व प्रजां पशून् मे पिन्वस्व अस्मिन् यज्ञ उपभूय इन्नु मे अविक्षोभाय परिधीन् दधामि धर्ता धरुणोधरीयान् अग्निर्द्वेषागुंसि निरितोऽनुदातै विच्छिनद्मि विधृतीभ्यागुं सपत्नान् जातान् भ्रातृव्यान् ये च जनिष्यमाणाः विशो यन्त्राभ्यां विधमाम्येनान् अहग्स्वानामुत्तमोऽसानि देवाः विशो यन्त्रेऽनुदमाने अरातिं विश्वं पाप्मानममतिं दुर्मरायुं सीदन्ती देवी सुकृतस्य लोके धृतीस्थो विधृती स्वधृती प्राणान् मयि धारयतं प्रजां मयि धारयतं पशून् मयि धारयतम् अयं प्रस्तर उभयस्य धर्ता धर्ता प्रयाजानामुतानुयाजानां सदाधारसमिधो विश्वरूपाः तस्मिन् सृचो अध्यासादयामि आरोह पथो जुहुदेवयानान् यत्र ऋषयः प्रथमजाये पुराणाः हिरण्यवक्षा चिरासंभृताङ्गा वहासि मा सुकृतां यत्र लोकाः अवाहं बाध उपभृता सपत्नान् चातान् भ्रातृव्यान् ये च जनिष्यमाणाः दोहै यज्ञगुं सुजुघामिव धेनुम् अहमुत्तरो भूयासम् अधरे मत्सपत्नाः यो मा वाचा मनसा दुर्मरायुः हृदारातीयादभिदासदग्ने इदमस्य चित्तमधरं ध्रुवायाः अहमुत्तरो भूयासम् अधरे मत्सपत्नाः ऋषभोऽसि शाक्वरः घृताचीनागुं सूनुः प्रियेण नाम्ना प्रिये सदसि सीद स्योनो मे सीद सुषदः पृथिव्यां प्रथयि प्रजया पशुभिः सुवर्गे लोके दिवि सीद पृथिव्यामन्तरिक्षे अहमुत्तरो भूयासम् अधरे मत्सपत्नाः यज्ञस्थालीहृतस्य पूर्णा अच्छिन्नपया शतधार उत्सः मारुतेन शर्मणा दैव्येन यज्ञोऽसि सर्वतः श्रितः सर्वतो मां भूतं भविष्यच्छ्रयतां शतं मे सन्त्वाशिषः सहस्रं मे सन्तु सूनृताः इरावतीः पशुमतीः प्रजापतिरसि सर्वतः श्रितः